तं स्वाहा तं स्वधा तं हि वषट्कार स्वरात्मिका सुधा तमक्षरे नित्ये त्रिधामत्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या ज्ञानुच्चज्ञाविशेषतः तमेव सा तं सावित्री तं देवी जननी परा तयैव धर्यते सर्वं तयैतत्सृज्यते जगत् तयैतत्पल्लते देवी तमक्षन्ते च सर्वदा विसृष्टौ सृष्टिरूपा तं स्थितिरूपा च पालने तथा संरीतिरूपान्ते जगतो स जगन्मये महाविद्या महामाया महामेधा महास्मृति महामहा च भवती महादेवी महासुरी प्रकृतिस्तञ्च सर्वस्व गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा तं स्त्री स्तनीश्वरी तं ह्रीस्तं बुद्धिबोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि तं शान्तिष्कान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापि निबाणभूषण्डी परिघायुधा सौम्या सौम्यतराशेष सौम्यवस्त्रसुन्दरी परापरानां परमा तमेव परमेश्वरी यच्च किञ्चित् कचिद् वस्तु सदसदखिलात्मिके तस्य सर्वस्य या शक्ति सा तं किं स्तूयते तदा जया तया जगत् सृष्टा जगत्पाता।